प्रातःकालस्य तद्धितप्रकरणस्य लिङ्क् स्थापितवान् मम कन्फ्यूषन् अभवत् तर्हि पश्यतु अत्र व्याकरणज्ञाने अतीतविपर्यासः एव कः भवति छन्दस्यः भवति वेदरक्षकः भवति स एव तादृश आत्मा वेदरक्षकः आत्मा सः छन्दसां केवलां योनिं छन्दोमयीं तनुं पश्यति इत्यर्थः तर्हि स्पष्टमस्ति छन्दस्यः आत्मा वैयाकरणः छन्दसां वेदानां केवलां निजरूपां योनिं मूलकारणं छन्दोमयीं शब्दब्रह्मस्वरूपां तनुं नादशरीरां पश्यति अनुपश्यति इत्यर्थः तावदेव तत्र एतस्य वक्तव्यमस्ति यदा अन्वयः उक्तः अर्थः अपि प्रतिपादितः तत्र पुनः इतोपि किमपि तदा विशिष्टं वक्तव्यम् इति तथा न दृश्यते तेन कारणेन अहमेतत् अग्रे गच्छामः वयम् अत्राति पठामः एकवारम् अनन्तरम् अग्रिमकारिकां प्रति गच्छामः अत्रातीतविपर्यासः केवलामनुपश्यति छन्दस्य छन्दसां योनिं आत्मा छन्दोमयीं तनुम् एवम् अग्रिमां कारिकां प्रति गच्छामः 22तमकारिकापर्यन्तम् एषः विषयः एव व्याकरणप्रयोजनानि तादृशप्रयोगाः एव भवन्ति तेन प्रतिवारं वक्तव्यं नास्ति तदा अग्रिमश्लोकः प्रत्यस्तमितभेदाय यद्वाचोरूपमुत्तमम् तदस्मिन्नेव तमसि ज्योतिशुद्धं विवर्तते पुनरेकवारं प्रत्यस्तमितभेदाय यद्वाचोरूपमुत्तमम् तदस्मिन्नेव तमसि ज्योतिशुद्धं विवर्तते तत्र पुनरपि स एव पुनरपि अस्मिन्नेव विषये इतोपि एका चर्चा अस्ति यदा वयं पूर्वं यदा कृतवन्तः वयं पूर्वं गतकारिकायाः अवतारिका सन्दर्भेऽपि वयं दृष्टवन्तः एकेव विषयः तत्र आत्मसाक्षात्कारस्यैव विषयः अस्ति तत्र अपरामेकां वेदोक्तिं स्वीकृत्य पुनः एतस्मिन् विषये चर्चा भवति तत्र ब्रह्मसाक्षात्कारः एव मोक्षहेतुः इति पूर्वमुक्तम् व्याकरणेन शब्दज्ञानमेव भवति इत्यपि उक्तम् तेन किं भवति यदा शब्दज्ञानात् भिन्नम् अस्ति आत्मसाक्षात्कारः तदपि उक्तम् तेन कारणेन व्याकरणं कथं मोक्षहेतुः भवति पूर्वकारिकायां यत्किमपि उक्तं तदेव अत्रापि तत्र विषयः चर्चायाः अग्रे अनुवर्तते सः विषयः अत्र पश्यन्तु भवन्तः अवतारिकाम् आत्मा अरे द्रष्टव्यः इति श्रुत्या आत्मसाक्षात्कारस्यैव तमेव विदित्वा अतिमृत्य अत्र एक इतोपि श्रुतिवाक्यं तत्र पुनः योजितं किमस्ति
तमेव विदित्वा अतिमृत्युमेति न अन्यपन्था विद्यते अयनाय इति उपनिषत् वाक्यम् अत्र कोट् कृतमस्ति। तमेव विदित्वा अतिमृत्युमेति न अन्यपन्था विद्यते अयनाय। कठोपनिषद् वाक्यमिति अहं पश्यामि, इदानीं सम्यक् न स्मरामि, कठोपनिषद् वाक्यमित्येव मम मनसि अस्ति। तर्हि तत्र श्रुत्या किं वदति? ब्रह्मसाक्षात्कारस्यापि बन्धनिवृत्ति, बन्धनिवृत्ति इत्युक्ते मोक्ष, अर्थात् बन्धनिवृत्तिहेतुता प्रतिपादिता। कस्य? ब्रह्मसाक्षात्कारस्यापि बन्धनिवृत्ति अर्थात् मोक्षहेतुता प्रतिपादिता। एवं च शब्दविवर्तस्य प्रत्यगात्मनः व्याकरणवेद्यत्वे अपि परब्रह्मणः व्याकरण अवेद्यतया कथं व्याकरणाध्ययनात् मोक्षः इत्याशंका निराचिकीर्षुः परब्रह्मणः व्याकरणवेद्यतोपपादनाय शब्दब्रह्मरूपतां पंचभिः श्लोकैः आह। इतः आरभ्य एषा कारिका अस्ति अष्टादश कारिका। अष्टादश, नवदश, एकविंशति, विंशति, एकविंशति, द्वाविंशति, द्वाविंशति श्लोकपर्यन्तं परब्रह्मणः व्याकरणवेद्यता, व्याकरणवेद्यता इत्युक्ते परब्रह्मणः ज्ञानं व्याकरणवेद्यमस्ति। अर्थात् व्याकरणद्वारा परमात्मज्ञानं भवति इति शब्दब्रह्मरूपतां प्रतिपादयति आचार्यः। किं मनसि निधाय प्रतिपादयति? निराचिकीर्षुः। निराचिकीर्षुः इत्युक्ते यः निराकरणं कर्तुम् इच्छा अस्ति तस्य, कर्तुम् इच्छा चिकीर्षा, कर्तुम् इच्छुः चिकीर्षुः। किं चिकीर्षुः? निराचिकीर्षुः। अर्थात् कं निराचिकीर्षुः? आशंकां निराचिकीर्षुः। कीदृशीम् आशंकां निराचिकीर्षुः? अर्थात् तत्र एताम् आशंकां शब्दविवर्तस्य प्रत्यगात्मनः व्याकरणवेद्यत्वेपि परब्रह्मणः व्याकरण अवेद्यता, परब्रह्मणः व्याकरण अवेद्यता अर्थात् व्याकरण ज्ञानद्वारा परब्रह्मणः ज्ञानं न भवति इति या आशंका अस्ति ताम् आशंकां निराचिकीर्षुः, ताम् आशंकां परिहर्तुम् अथवा ताम् आशंकां निवारयितुम् आचार्यः किं करोति? परब्रह्मणः व्याकरणवेद्य तो व्याकरणवेद्यता उपपादनाय अर्थात् व्याकरणवेद्यता, कस्य व्याकरणवेद्यता उपपादनाय शब्दब्रह्मरूपतां पंचभिः श्लोकैः आह इति अस्ति। तर्हि अत्र पञ्चश्लोकानामपि एषः एव विषयः भवति अग्रे चर्चायाः। इदानीं प्रथमकारिका एषा। अत्र वयं पश्यामः कारिकायाः बहु विस्तृतविवरणस्य आवश्यकता नास्ति, अत्यन्त सरला कारिका अस्ति, बहु विवरणविषयाः अत्र न सन्ति। तथापि पश्यामः। प्रत्यस्तमितभेदायाः यद्वाचः रूपम् उत्तमं तद् अस्मिन् एव तमसि ज्योतिः शुद्धं विवर्तते इति पदच्छेदः। क्षम्यतां मम वारं प्रत्यस्तमितभेदायाः इति एकं पदं, प्रत्यस्तमितभेदायाः इति एकं पदं। यत् वा रूपम् उत्तमं तद् अस्मिन् एव तमसि ज्योतिः शुद्धं विवर्तते इति पदच्छेदः। प्रत्यस्तमितभेदायाः यत् वाचः रूपम् उत्तमं तद् अस्मिन्नेव
तमसि ज्योतिः शुद्धं विवर्तते इति पदच्छेदः। तर्हि तत्र एकैकं वाक्यम् एकैकं शब्दं वयं पश्यामः। प्रत्यस्तमिदभेदायाः वाचः इति। वाचः वाचः इत्युक्ते वाक्स्वरूपस्य इत्यर्थः। वाक्स्वरूपस्य इत्युक्ते तस्य विशेषणमस्ति प्रत्यस्तमिदभेदायाः इति तस्य विशेषणं। कस्य विशेषणं? वाचः इत्यस्य विशेषणं। प्रत्यस्तमिदभेदा प्रत्यस्तमिदभेदा नाम किमस्ति? प्रत्यस्तमिदभेदा नाम तस्य आशयः तस्य एवम् आशयः भवति। तत्र वयं जानीमः, एकम् उदाहरणं भवतां पुरतः पूर्वम् उक्तवान् अस्मि। एकं स्फटिकं भवति, तस्य स्फटिकस्य समीपं तत्र किं भवति? एकस्य स्फटिकस्य समीपं वयं जपाकुसुमं स्थापयामः, तर्हि स्फटिकस्यापि वर्णः जपाकुसुमस्य वर्णः इव भासेत। तद् वस्तुतः जपाकुसुमस्य वर्णः नास्ति, क्षम्यतां, स्फटिकस्य वर्णः नास्ति। तद् केवलं किमस्ति? तत्र जपाकुसुमस्य जपाकुसुमस्य वर्णस्य प्रतिबिम्बत्वमस्ति तत्र। एवम् अत्रापि ध्वनिरूपेण शब्दः गोचरः भवति। अस्माकं शब्दः गोचरः भवति। कदा गोचरः भवति? ध्वनिना। तत्र प्राकृतध्वनिः अपि अस्ति, वैकृतध्वनिरपि अस्ति, द्विधा अस्ति। अग्रिमकारिकायां तस्य विवरणं भवति। परन्तु वयं जानीमः तत्र ध्वनिः इति वस्तुतः अनित्यमस्ति। तद् उभयदा भवति। एक प्राकृतध्वनि इत्यपि भवति, अनन्तरम् एक वैकृतध्वनि इत्यपि भवति। तत्र ध्वनि इति वस्तुतः कलरिंग अस्ति। कस्य? शब्दस्य। ध्वनिना रञ्जितः अस्ति शब्दः, रञ्जितः अस्ति, रागः रञ्जितः अस्ति। रज्यते अनेन इति रागः वयं जानीमः, तद्धितप्रकरणेपि वयं पठितवन्तः। रज्यते अनेन इति रागः। तर्हि ध्वनिना रञ्जितः अस्ति शब्दः। शब्दः नाम वस्तुतः कीदृशः अस्ति? उपसंहृतक्रमः अस्ति। तस्य कोऽपि क्रमः नास्ति, अक्रमः अस्ति शब्दः। तर्हि तस्य सक्रमत्वम् इदानीम् एकघण्टा अहम् उपविश्य भवतां सर्वेषां बोर् कुर्वन् अस्मि। क्रमशः एकैकं वाक्यम् उक्त्वा अयं कश्चन क्रमः अस्ति। सः क्रमः कीदृशः? संहृतक्रमः अस्ति। अर्थात् 1 by 1 इति वयं वदामः। परन्तु शब्दस्य तथा नास्ति। अयं क्रमः वर्ण पद वाक्य इति यः क्रमः भवति, सः क्रमः वस्तुतः शब्दस्य नास्ति। सः भेदः शब्दस्य नास्ति। सः भेदः आरोपितभेदः। केन आरोपितभेदः? ध्वनिना आरोपितः भेदः। ध्वनि तत्र कारणं। शब्दस्य वर्ण पद वाक्यरूपेण गोचरः भवति। तस्य कारणं किमस्ति? ध्वनिः अस्ति। यदा स्फटिकस्य पुरतः जपाकुसुमं स्थापयामः, तर्हि जपाकुसुमस्य रक्तवर्णः स्फटिके यदा प्रतिबिम्बते, तद्वत् शब्दे ध्वनिः प्रतिबिम्बते। ध्वनौ वर्णपदवाक्यभेदानि भवन्ति, भेदः भवति, शब्दे नास्ति। तर्हि तादृशभेदः यत्र प्रत्यस्तमितः भवति इति। प्रत्यस्तमितः भवति इत्युक्ते यस्य मनसि सः भेदः, अर्थात् प्रत्यस्तमिद वाक् भवति, प्रत्यस्तमिद भेदा वाक् इत्युक्ते तत्र ये भेदाः भवन्ति ते सर्वे भेदाः अस्तमिताः। तादृशवाक् इत्युक्ते तत्र कीदृशं? प्रत्यस्तमिद वाक् इत्युक्ते प्रत्यस्तमिदायाः
उपसंहृतक्रमायाः वाचः किमस्ति यद् तत्र किम् उक्तं पुनः अग्रे उक्तं पश्यतु एकवारं पुनः पश्यामः प्रत्यस्तमितभेदायाः इत्युक्ते भेदरहित वाक्स्वरूपस्य इत्यर्थः प्रत्यस्तमितभेदायाः यत् वाचः वाक्स्वरूपस्य यत् उत्तमं रूपम् अस्ति यत् उत्तमं रूपम् अस्ति कीदृशं यत् अविवृत्तं रूपं कस्य प्रत्यस्तमितभेदायाः वाचः यत् उत्तमं रूपं यत् सर्वोत्तमं ब्रह्मस्वरूपम् इत्यर्थः यदा प्रथमं भेदाः अस्तमिताः भवन्ति यत्र भेदाः अस्तमिताः भवन्ति तत्र किं भवति तत्र भवति उत्तमं रूपं पुनः भवति यदि भेदः अस्तमितः चेत् उत्तमं रूपं दृश्यते या यद् सर्वोत्तमं ब्रह्मस्वरूपं भवति तत् यत् शुद्धं ज्योतिः तद् वस्तुतः माया उपप्लवरहितं ज्योतिः इति अर्थात भ्रम इत्यादि मायारूपतः बहिरागतं माया उपप्लवरूपेण भवति तेन कारणेन विवृतं भवति यदा तत्र उक्तं खलु यदा अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं विवर्तते इति भवति अत्र अविवृत्तमस्ति अर्थात् विवर्तः नास्ति अर्थात् किं भवति माया उपप्लवरहितम् अर्थात् माया पाशः यः भवति तस्मात् पाशाद् रहितं ज्योतिः शब्दाख्यं ज्योतिः कीदृशं ज्योतिः प्रकाश अप्रकाशकयोः प्रकाशकम् ज्योतिः इत्यर्थः तत् प्रकाशस्यापि ज्योतिः भवति प्रकाशकस्यापि ज्योतिः भवति तदेव प्रकाशस्यापि प्रकाशकमस्ति प्रकाशकस्यापि प्रकाशकमस्ति यद् शुद्धं ज्योति अर्थात् कल्मषरहितं ज्ञानं किं प्राप्नोति तद् तस्मिन्नेव तमसि तद् तस्मिन्नेव अज्ञानरूपे अंधकारे तद् ज्योतिः कुत्र तिष्ठति अस्मिन्नेव वैकृतध्वनिरूपे तमसि अंधकारे विवर्तते आच्छादित इव वर्तते अर्थात् किमस्ति उत्तमं ज्योति कस्य उत्तमं ज्योति प्रत्यस्तमितभेदायाः वाचः अविवृत्तं रूपं शुद्धं ज्योतिः कुत्र तिष्ठति तद् अस्मिन्नेव वैकृतध्वनिरूपे तमसि अंधकारे विवर्तते आच्छादित एव वर्तते अर्थात् तद् अन्विष्य अन्यत्र गन्तव्यं नास्ति तद् ज्योतिः कीदृशी ज्योतिः शुद्धं ज्योतिः आवृतमस्ति अत्र आवृतमस्ति तत् केन आवृतमस्ति वैकृतध्वनिना वैकृतध्वनिरूपे तमसि अंधकारे विवर्तते आच्छादितं भवति तेन कारणेन वयं यावत् पर्यन्तं ज्ञानं न भवति तावत् पर्यन्तम् अवगन्तुं न शक्नुमः तत् पश्यतु यदा वयं वदामः भगवद्गीतायाम् उच्यते धूमेन आव्रियते वह्निः इति अस्य उदाहरणं यदा तत् प्रत्यक्षम् अत्यन्तं मधुरं मनोहरम् उदाहरणमस्ति किं धूमेन आव्रियते वह्निः यदा वह्निः भवति वह्निः किं भवति यदा वयं काष्ठं ज्वालयामः काष्ठं ज्वालयित्वा वयं तत्र स्थापयामः किञ्चित् अनन्तरं किं भवति तत्र धूमेन सः अग्निः आवृतः भवति अग्निः तत्र अस्ति एव अग्निः कुत्रापि अन्यत्र नास्ति अग्निः तत्रैव अस्ति परन्तु किं भवति धूमेन सः अग्निः आवृतः भवति एवमेवम् अत्रापि ज्योतिः अस्ति वाक् प्रत्यस्तमितभेदायाः वाचः शुद्धं ज्योतिः अत्र अस्ति एव परन्तु किं भवति इत्युक्ते वैकृतध्वनिरूपे तमसि तद् आच्छादितं भवति विवर्तते आच्छादितं भवति यदा तत्र भगवद्गीतायाः एतद् बहु उत्तम किं धूमेन आव्रियते वह्निः यदा दर्शो मलेन च
यथोल्भेन आवृतो गर्भः तदा तेन एतम् आवृतम् इति अस्ति। तदेव अत्र अस्मिन् सन्दर्भे स्मरणम् आयाति, तं श्लोकं स्मरणम् आयाति इदानीम् अत्र। तर्हि अन्धकारे तद् विवर्तते इति तस्य आशयः। इत्युक्ते वस्तुतः वर्णपदवाक्यैः यः भेदः भवति, यदा सः भेदः निर्गतः भवति, सः भेदः निर्गतः भवति चेत् यद् शुद्धं ज्योतिः भवति तद् वस्तुतः तत् शुद्धं ज्योतिः किं भवति? अस्मिन्नेव वैकृतध्वनिरूपे तमसि अन्धकारे विवर्तते, आच्छादितः वर्तते। तर्हि तत्र पुनः तस्य स्वरूपं कीदृशमस्ति? प्राकृतध्वनिरूपं किमस्ति, वैकृतध्वनिः किमस्ति, तस्मात् शब्दस्य भेदः कः इत्यादि विषये अग्रिमश्लोकेषु आचार्यः प्रतिपादयति। किञ्चित् इतः आरभ्य अग्रिमश्लोकात् आरभ्य स्फोटतत्त्वस्य प्रतिपादनस्य आरम्भं करोति। वैयाकरणानां मूलतत्त्वं मूलसिद्धान्तमस्ति स्फोटसिद्धान्तः। स्फुट्यते अनेन, अवगम्यते अनेन इति स्फोटः। स्फोटः इति ब्लास्ट् इत्यर्थे नास्ति। स्फोटः इति वैयाकरणः स्फोटवादिनः इत्युक्ते वैयाकरणाः बोम्ब् ब्लास्टिङ्ग् कुर्वन्ति इति नास्ति। स्फोटः इति विस्फोटः इति अर्थः नास्ति। स्फुटते, स्फुटति अनेन इति, अर्थात् अवगम्यते इत्यर्थे तस्य शब्दस्य प्रयोगः भवति। तस्मिन् विषये वयम् अग्रिमश्लोके अग्रिमवर्गे वयं तस्मिन् विषये पश्यामः। पुनरपि एकवारम् एतस्याः कारिकायाः अन्वयम् उक्त्वा वयम् एकवारं पठित्वा अत्र समापयामः। अन्वयक्रमः: प्रत्यस्तमितभेदायाः वाचः यद् उत्तमं रूपम् अस्ति, यद् उत्तमं रूपम् अस्ति, यत् शुद्धं ज्योतिः अस्ति। द्वयमपि तत्रैव, यद् उत्तमं रूपम् अस्ति, यत् शुद्धं ज्योतिः अस्ति, तत् इति अस्ति इति अस्माभिः योजनीयम्, अनन्तरं तत् इति योजनीयं। तत् शुद्धं ज्योतिः अस्मिन्नेव तमसि इत्युक्ते अस्मिन्नेव वैकृतरूपे तमसि किमस्ति? विवर्तते इत्युक्ते प्रपञ्चरूपेण अथवा भिन्नरूपेण विवर्तते इत्युक्ते आच्छादितः वर्तते इत्यर्थः। सामान्यमेतस्य विवरणं जातमिति अहं पश्यामि। इदानीं वयं श्लोकम् एकवारं पठामः। श्लोकम् एकवारं पठित्वा अद्यतनवर्गम् अत्र वयं समापयामः। भवन्तः अपि पठन्तु। प्रत्यस्तमितभेदायाः यद्वाचो रूपमुत्तमम् तदस्मिन्नेव तमसि ज्योतिःशुद्धं विवर्तते। एवं मम द्वित्रि सूचनाः सन्ति। भवन्तः सर्वे तद्